श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। नवमः सर्गः संकुलान्तः पुरम् तस्यालयवरिष्ठस्य मध्ये विपुलमायतम् तस्यालयवरिष्ठस्य मध्ये विपुलमायतम् ददर्श भवनश्रेष्ठम् हनुमान् मारुतात्मजः ददर्श भवनश्रेष्ठम् हनुमान् मारुतात्मजः तस्यालयवरिष्ठस्य मध्ये विपुलमायतम् ददर्श भवनश्रेष्ठम् हनुमान् मारुतात्मजः अर्धयोजनविस्तीर्णम् आयतं योजनं हि तत् अर्धयोजनविस्तीर्णम् आयतं योजनं हि तत् भवनं राक्षसेन्द्रस्य बहुप्रासादसङ्कुलम् भवनं राक्षसेन्द्रस्य बहुप्रासादसङ्कुलम् अर्धयोजनविस्तीर्णम् आयतं योजनं हि तत् भवनं राक्षसेन्द्रस्य बहुप्रासादसङ्कुलम् मार्गमाणस्तु वैदेही सीता मायतलोचना मार्गमाणस्तु वैदेही सीता मायतलोचना सर्वतः परिचक्राम हनुमानरिसूदनः सर्वतः परिचक्राम हनुमानरिसूदनः मार्गमाणस्तु वैदेही सीता मायतलोचना सर्वतः परिचक्राम हनुमानरिसूदनः उत्तमं राक्षसावासम् हनुमानवलोकयन् उत्तमं राक्षसावासम् हनुमानवलोकयन् आससादाथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् आससादाथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् उत्तमं राक्षसावासम् हनुमानवलोकयन् आससादात लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् चतुर्विषाणैर्द्विरदैः त्रिविषाणैस्तथैव च चतुर्विषाणैर्द्विरदैः त्रिविषाणैस्तथैव च परिक्षिप्तमसम्बाधम् रक्ष्यमाणमुदायुधैः परिक्षिप्तमसम्बाधम् रक्ष्यमाणमुदायुधैः चतुर्विषाणैर्द्विरदैः त्रिविषाणैस्तथैव च परिक्षिप्तमसम्बाधम्
रक्ष्यमाणमुदायुधैः राक्षसीभिश्च पत्नीभिः राक्षसीभिश्च पत्नीभिः रावणस्य निवेशनम् रावणस्य निवेशनम् राक्षसीभिश्च पत्नीभिः राक्षसीभिश्च पत्नीभिः रावणस्य निवेशनम् रावणस्य निवेशनम् आहृताभिश्च विक्रम्य आहृताभिश्च विक्रम्य राजकन्याभिरावृतम् राजकन्याभिरावृतम् आहृताभिश्च विक्रम्य आहृताभिश्च विक्रम्य राजकन्याभिरावृतम् राजकन्याभिरावृतम् राक्षसीभिश्च पत्नीभिः रावणस्य निवेशनम् आहृताभिश्च विक्रम्य राजकन्याभिरावृतम् तन्नक्रमकराकीर्णम् तन्नक्रमकराकीर्णम् तिमिङ्गिलझषाकुलम् तिमिङ्गिलझषाकुलम् तन्नक्रमकराकीर्णम् तन्नक्रमकराकीर्णम् तिमिङ्गिलझषाकुलम् तिमिङ्गिलझषाकुलम् वायुवेगसमाधूतम् वायुवेगसमाधूतम् पन्नगैरिव सागरम् पन्नगैरिव सागरम् वायुवेगसमाधूतम् वायुवेगसमाधूतम् पन्नगैरिव सागरम् पन्नगैरिव सागरम् तन्नक्रमकराकीर्णम् तिमिङ्गिलझषाकुलम् वायुवेगसमाधूतम् पन्नगैरिव सागरम् याहि वैश्रवणे लक्ष्मीः याहि वैश्रवणे लक्ष्मीः याचेन्द्रे हरिवाहने याचेन्द्रे हरिवाहने याहि वैश्रवणे लक्ष्मीः याहि वैश्रवणे लक्ष्मीः याचेन्द्रे हरिवाहने याचेन्द्रे हरिवाहने सा रावणगृहे सर्वा सा रावणगृहे सर्वा नित्यमेवानपायिनी नित्यमेवानपायिनी सा रावणगृहे सर्वा सा रावणगृहे सर्वा नित्यमेवानपायिनी नित्यमेवानपायिनी याहि वैश्रवणे लक्ष्मीः याचेन्द्रे हरिवाहने सा रावणगृहे सर्वा नित्यमेवानपायिनी या च राज्ञः कुबेरस्य या च राज्ञः कुबेरस्य यमस्य वरुणस्य च यमस्य वरुणस्य च या च राज्ञः कुबेरस्य या च राज्ञः कुबेरस्य यमस्य वरुणस्य च यमस्य वरुणस्य च तादृशी तद्विशिष्टा वा तादृशी तद्विशिष्टा वा वृद्धि रक्षो गृहेष्विह वृद्धि रक्षो गृहेष्विह तादृशी तद्विशिष्टा वा तादृशी तद्विशिष्टा वा वृद्धि रक्षो गृहेष्विह वृद्धि रक्षो गृहेष्विह या च राज्ञः कुबेरस्य यमस्य वरुणस्य च तादृशी तद्विशिष्टा वा वृद्धि रक्षो गृहेष्विह तस्य हर्म्यस्य मध्यस्थम् तस्य हर्मस्य मध्यस्थम् वेश्म चान्यः सुनिर्मितम् वेश्म चान्यः सुनिर्मितम् तस्य हर्मस्य मध्यस्थम् तस्य हर्मस्य मध्यस्थम् वेश्म चान्यः सुनिर्मितम् वेश्म चान्यः सुनिर्मितम् बहुनिर्यूह संकीर्णम् बहुनिर्यूह संकीर्णम् ददर्श पवनात्मजः ददर्श पवनात्मजः बहुनिर्यूह संकीर्णम् बहुनिर्यूह संकीर्णम् ददर्श पवनात्मजः ददर्श पवनात्मजः तस्य हर्म्यस्य मध्यस्थम् वेश्म चान्यः सुनिर्मितम् बहुनिर्यूह संकीर्णम् ददर्श पवनात्मजः ब्रह्मणोऽर्थे कृतं दिव्यम् ब्रह्मणोऽर्थे कृतं दिव्यम् दिवि यद्विश्वकर्मणा दिवि यद्विश्वकर्मणा ब्रह्मणोऽर्थे कृतं दिव्यम् ब्रह्मणोऽर्थे कृतं दिव्यम् दिवि यद्विश्वकर्मणा दिवि यद्विश्वकर्मणा विमानं पुष्पकं नाम विमानं पुष्पकं नाम सर्वरत्न
सर्वरत्नविभूषितम् सर्वरत्नविभूषितम् विमानं पुष्पकं नाम विमानं पुष्पकं नाम सर्वरत्नविभूषितम् सर्वरत्नविभूषितम् ब्रह्मणो ते कृतं दिव्यम् दिवि यद्विश्वकर्मणा विमानं पुष्पकं नाम सर्वरत्नविभूषितम् परेण तपसा लेभे परेण तपसा लेभे यत्कुबेरपितामहात् यत्कुबेरपितामहात् परेण तपसा लेभे परेण तपसा लेभे यत्कुबेरः पितामहात् यत्कुबेरपितामहात् कुबेरमोजसा जित्वा कुबेरमोजसा जित्वा लेभे तद्राक्षसेश्वरः लेभे तद्राक्षसेश्वरः कुबेरमोजसा जित्वा कुबेरमोजसा जित्वा लेभे तद्राक्षसेश्वरः लेभे तद्राक्षसेश्वरः परेण तपसा लेभे यत्कुबेरपितामहात् कुबेरमोजसा जित्वा लेभे तद्राक्षसेश्वरः ईहा मृगसमायुक्तैः ईहा मृगसमायुक्तैः कार्तस्वरहिरण्मयैः कातस्वरहिरण्मयैः ईहा मृगसमायुक्तैः ईहा मृगसमायुक्तैः कार्तस्वरहिरण्मयैः कातस्वरहिरण्मयैः सुकृतैराचितं स्तम्भैः सुकृतैराचितं स्तम्भैः प्रदीप्तमिव च श्रिया प्रदीप्तमिव च श्रिया सुकृतैराचितं स्तम्भैः सुकृतैराचितं स्तम्भैः प्रदीप्तमिव च श्रिया प्रदीप्तमिव च श्रिया इहा मृगसमायुक्तैः कातस्वरहिरण्मयैः सुकृतैराचितं स्तम्भैः प्रदीप्तमिव च श्रिया मेरुमन्दरसङ्काशैः मेरुमन्दरसङ्काशैः आलिकद्भिरिवाम्बरम् आलिकद्भिरिवाम्बरम् मेरुमन्दरसङ्काशैः मेरुमन्दरसङ्काशैः आलिकद्भिरिवाम्बरम् आलिकद्भिरिवाम्बरम् कूटागारेषु भाकारैः कूटागारेषु भाकारैः सर्वतः समलङ्कृतम् सर्वतः समलङ्कृतम् कूटागारेषु भाकारैः कूटागारेषु भाकारैः सर्वतः समलङ्कृतम् सर्वतः समलङ्कृतम् मेरुमन्दरसङ्काशैः आलिकद्भिरिवाम्बरम् कूटागारेषु भाकारैः सर्वतः समलङ्कृतम् ज्वलनार्कप्रतीकाशम् ज्वलनार्कप्रतीकाशम् सुकृतं विश्वकर्मणा सुकृतं विश्वकर्मणा ज्वलनार्कप्रतीकाशम् ज्वलनार्कप्रतीकाशम् सुकृतं विश्वकर्मणा सुकृतं विश्वकर्मणा हेमसोपानसंयुक्तम् हेमसोपानसंयुक्तम् चारुप्रवरवेदिकम् चारुप्रवरवेदिकम् हेमसोपानसंयुक्तम् हेमसोपानसंयुक्तम् चारुप्रवरवेदिकम् चारुप्रवरवेदिकम् ज्वलनार्कप्रतीकाशम् सुकृतं विश्वकर्मणा हेमसोपानसंयुक्तम् चारुप्रवरवेदिकम्